श्रीमन्नारायणीयम् अथ तृतीयस्कन्धः पञ्चदशं दशकम् कपिलोपदेशः। मतिरिह गुणसक्ता बन्धकृतेष्वसक्तात् अमृतकृतुपरुन्धे भक्तियोगस्तु सक्तिम् महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः। प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान् अपि हृदपिदसाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः। प्रकृतिगतगुणौघैर्नाज्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वा लोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः। विमलमतिरुपातैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः। मम गुणगणलीला कर्णनैकीर्तनाद्यैः मयि सुरसरिदोघ प्रख्यचित्तानुवृत्तिः भवति परमभक्तिस्सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः। अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् श्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्य भक्तः कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः। युवति जठर किन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यं पुनरपि बत मोह्यत् एव तारुण्य काले कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः। पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणार्धोपगामी मयि निहितमकामन् कर्म तु तत्पदार्थं कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः। इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थो वर्तसे प्रागुदीच्याम्। श्रीकृष्ण शरणं मम सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं
सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपादत्स्वभक्तिम्। श्रीहरिये नमः। सर्वत्र गोविन्द नाम संकीर्तनम्। गोविन्द गोविन्द।